ॐ शं शनिश्चराय नमः शनियमस्य विशेष नमः कृष्णाय नीलाय क्षितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरौनेत तवै नमः नमो दीर्घाय शुष्काय कालदंशनमस्तुते नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करीभयदाय च अधो दुष्टे नमस्ते स्तु संवर्तक नमस्तु ते नमो मन्दगते तुभ्यं निशिशाय नमोस्तु ते तपसादग्धदेहाय नित्यं योगरताय च नमो नित्यं शुदार्ताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेस्तु स्तु कश्यपात्मजसु ददासि वैराज्यं रुष्टो हर्षि तत्क्षणात् देवसुरमनुष्याश्च रगा त्वया विलोकिता सर्वे नाशं यान्ति प्रसाद कुरु मे सौरे वारदो भवभास्करे एवं स्तुतः सदा ग्रहराजो महाबलः